श्रीमच्छङ्करभगवत्पादविरचितं ऐतरेयोपनिषद्भाष्यं प्रथमः अध्यायः प्रथमः खण्डः परिसमाप्तं कर्म सह परब्रह्मविषयविज्ञानेन। सैषा कर्मणो ज्ञानसहितस्य परा गतिरुक्तविज्ञानद्वारेणोपसंहृता। एतत् सत्यं ब्रह्म प्राणाख्यम्। एष एको देवः। एतस्यैव प्राणस्य सर्वे देवा विभूतयः। एतस्य प्राणस्यात्मभावं गच्छन् देवता अप्येति इत्युक्तम्। सोऽयं देवताप्ययलक्षणः परः पुरुषार्थः। एष मोक्षः। स चायं यथोक्तेन ज्ञानकर्मसमुच्चयेन साधनेन प्राप्तव्यो नातः परमस्तीत्येके प्रतिपन्नाः। तान्निराचिकीर्षुरुत्तरं केवलात्मज्ञानविधानार्थम् आत्मा वा इदम् इत्याद्याः। कथं पुनरकर्मसम्बन्धि केवलात्मविज्ञानविधानार्थ उत्तरो ग्रन्थ इति गम्यते अन्यार्थानवगमात्। तथा च पूर्वोक्तानां देवतानामज्ञादीनां संसारित्वं दर्शयिष्यत्यशनायादिदोषवत्त्वेन तमशनाया पिपासाभ्यामन्ववार्जत् इत्यादिना। अशनायादिमत् सर्वं संसार एव परस्य तु ब्रह्मणोशनायाद्यत्ययश्रुतेः भवत्वेवं केवलात्मज्ञानं मोक्षसाधनं न त्वत्राकर्म्यैवाधिक्रियते विशेषाश्रवणात्। अकर्मिण आश्रम्यन्तस्येहाश्रवणात्। कर्म च बृहति सहस्रलक्षणं प्रस्तुत्य अनन्तरमेवात्मज्ञानं प्रारभ्यते। तस्मात् कर्म्यैवाधिक्रियते न च कर्मासम्बन्ध्यात्मविज्ञानम्। पूर्ववदन्ते उपसंहारात्। यथा कर्मसम्बन्धिनः पुरुषस्य सूर्यात्मनः स्थावरजङ्गमादिसर्वप्राण्यात्मत्वमुक्तं ब्राह्मणेन मन्त्रेण च सूर्य आत्मा इत्यादिना। तथैव एष ब्रह्मैष इन्द्रः इत्याद्युपक्रम्य सर्वप्राण्यात्मत्वम् यच्च स्थावरम् सर्वं तत्प्रज्ञानेत्रम् इत्युपसंहरिष्यति। तथा च संहितोपनिषत् एतं ह्येव बहुरुचा महत्युक्ते मीमांसन्ते इत्यादिना कर्मसम्बन्धित्वमुक्त्वा सर्वेषु भूतेष्वेतमेव ब्रह्मेत्याचक्षते इत्युपसंहरति। तथा तस्यैव योऽयमशरीरः प्रज्ञात्मा इत्युक्तस्य यश्चासावादित्य एकमेव तदिति विद्यात् इत्येकत्वमुक्तम्। इहापि कोऽयमात्मा इत्युपक्रम्य प्रज्ञात्मत्वमेव प्रज्ञानं ब्रह्म इति दर्शयिष्यति। तस्मान्न कर्मसम्बन्ध्यात्मज्ञानं पुनरुक्त्यानर्थक्यमिति चेत् प्राणो वा अहमस्मिरुषे इत्यादि ब्राह्मणेन सूर्य आत्मा इति च मन्त्रेण निर्धारितस्यात्मनः आत्मा वा इदम् इत्यादि ब्राह्मणेन कोऽयमात्मा इति प्रश्नपूर्वकं पुनर्निर्धारणं पुनरुक्तमनर्थकमिति चेत् न तस्यैव धर्मान्तरविशेषनिर्धारणार्थत्वान्न पुनरुक्ततादोषः। कथं तस्यैव कर्मसम्बन्धिनो जगत्सृष्टिस्थितिसंहारादिधर्मविशेषनिर्धारणार्थत्वात् केवलोपास्त्यर्थत्वाद्वा अथवा
आत्मेत्यादिः परो ग्रन्थसन्दर्भः आत्मनः कर्मिणः कर्मणोऽन्यत्रोपासनाप्राप्तौ कर्मप्रस्तावे विहितत्वाद्वा केवलोऽप्यात्मोपास्य इत्येवमर्थः। भेदाभेदोपास्यत्वाच्च एक एवात्मा कर्मविषये भेददृष्टिभाक् स एवाकर्मकाले अभेदेनाप्युपास्य इत्येवमपुनरुक्तता। विद्यां चाविद्यां च यस्तद्वेदोभयं सः अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते इति कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः इति च वाजिनाम्। न च वर्षशतात्परमायुर्मर्त्यानां येन कर्मपरित्यागेन आत्मानमुपासिता दर्शितं च तावन्ति पुरुषायुषोऽहनां सहस्राणि भवन्ति इति। वर्षशतं चायुः कर्मणैव व्याप्तं दर्शितश्च मन्त्रः कुर्वन्नेवेह कर्माणि इत्यादिः। तथा यावज्जीवमग्निहोत्रं जुहोति यावज्जीवं दर्शपूर्णमासाभ्यां यजेत इत्याद्याश्च तं यज्ञपात्रैर्दहन्ति इति च। ऋणत्रयश्रुतेश्च तत्र हि पारिव्राज्यादिशास्त्रं व्युत्थायाथ भिक्षाचर्यं चरन्ति इत्यात्मज्ञानस्तुति परोर्थवादोऽनधिकृतार्थो वा न परमार्थात्मविज्ञाने फलादर्शने क्रियानुपपत्तेः यदुक्तं कर्मिणा एव चात्मज्ञानं कर्मसम्बन्धी चेत्यादि तन्न परं ह्याप्तकामं सर्वसंसारदोषवर्जितं ब्रह्माहमस्मीत्यात्मत्वेन विज्ञाने कृतेन कर्तव्येन वा प्रयोजनमात्मनोपश्यतः फलादर्शने क्रिया नोपपद्यते। फलादर्शनेऽपि नियुक्तत्वात् करोतीति चेत् न नियोगाविषयात्मदर्शनात् इष्टयोगमनिष्टवियोगं वात्मनः प्रयोजनं पश्यंस्तदुपायार्थी यो भवति स नियोगस्य विषयो दृष्टो लोके न तु तद्विपरीतनियोगाविषयब्रह्मात्मत्वदर्शी। ब्रह्मात्मत्वदर्श्यपि संश्चेन्नियुज्येत नियोगाविषयोऽपि सन्न कश्चिन्न नियुक्त इति सर्वं कर्म सर्वेण सर्वदा कर्तव्यं प्राप्नोति। तच्चानिष्टं न च स नियोक्तुं शक्यते केनचित् आम्नायसापि तत्प्रभवत्वात् न हि स्वविज्ञानोत्थेन वचसा स्वयं नियुज्यते नापि बहुवित्स्वामी अविवेकिना वृत्त्येन। आम्नायस्य नित्यत्वे सति स्वातन्त्र्यात् सर्वां प्रति नियोक्तृत्वसामर्थ्यमिति चेत् न उक्तदोषात्। तथापि सर्वेण सर्वदा सर्वमविशिष्टं कर्म कर्तव्यमित्युक्तो दोषोऽप्यपरिहार्य एव तदपि शास्त्रेणैव विधीयत इति चेत् यथा कर्मकर्तव्यता शास्त्रेण कृता तथा तदप्यात्मज्ञानं तस्यैव कर्मिणः शास्त्रेण विधीयत इति चेत् न विरुद्धार्थबोधकत्वानुपपत्तेः। न ह्येकस्मिन् कृताकृतसम्बन्धित्वं तद्विपरीतत्वं च बोधयितुं शक्यम्। शीतोष्णत्वमिवाग्नेः न चेष्टयोगचिकीर्षा आत्मनोनिष्टवियोगचिकीर्षा च शास्त्रकृता सर्वप्राणिनां तद्दर्शनात्। शास्त्रकृतं चेत् तदुभयं गोपालादीनां न दृश्येत।
अशास्त्रज्ञत्वात् तेषां यद्धि स्वतो प्राप्तं तच्छास्त्रेण बोधयितव्यं तच्चेत् कृतकर्तव्यताविरोध्यात्मज्ञानं शास्त्रेण कृतं कथं तद्विरुद्धां कर्तव्यतां पुनरुत्पादयेत् शीततामिवाग्नौ तम इव च भानौ न बोधयत्येवेति चेत् न स म आत्मेति विद्यात् प्रज्ञानं ब्रह्म इति चोपसंहारात् तदात्मानमेवावेत् तत्त्वमसि इत्येवमादिवाक्यानां तत्परत्वात् उत्पन्नस्य च ब्रह्मात्मविज्ञानस्याबाध्यमानत्वान्नानुत्पन्नं भ्रान्तं वा इति शक्यं वक्तुम् त्यागेऽपि प्रयोजनाभावस्य तुल्यत्वमिति चेत् नाकृतेनेह कश्चन इति स्मृतेः य आहुर्विदित्वा ब्रह्म व्युत्थानमेव कुर्यादिति तेषामप्येष समानो दोषः प्रयोजनाभाव इति चेत् न अक्रियामात्रत्वाद्व्युत्थानस्य अविद्यानिमित्तो हि प्रयोजनस्य भावः न वस्तुधर्मः सर्वप्राणिनां तद्दर्शनात् प्रयोजनतृष्णया च प्रेर्यमाणस्य वाङ्मनःकायैः प्रवृत्तिदर्शनात् सोकामयत जाया मे स्यात् इत्यादिना पुत्रवित्तादि पाङ्क्तलक्षणं काम्यमेवेति उभे ह्येते साध्यसाधनलक्षणे एषणे एव इति वाजसने ब्राह्मणेवधारणात् अविद्याकामदोषनिमित्ताया वाङ्मनःकायप्रवृत्तेः पाङ्क्तलक्षणाया विदुषो विद्यादिदोषाभावादनुपपत्तेः क्रियाभावमात्रं व्युत्थानम् न तु यागादिवदनुष्ठेयरूपं भावात्मकम् तच्च विद्यावत्पुरुषधर्म इति न प्रयोजनमन्वेष्टव्यम् न हि तमसि प्रवृत्तस्य उदित आलोके यद्गर्तकण्टकाद्यपतनम् तत्किं प्रयोजनमिति प्रश्नार्हम् व्युत्थानं तर्ह्यर्थप्राप्तत्वान्न चोदनार्थ इति गार्हस्थ्ये चेत्परं ब्रह्मविज्ञानं जातं तत्रैवास्त्वकुर्वत आसनं न ततोऽन्यत्र गमनमिति चेत् न कामप्रयुक्तत्वाद्गार्हस्थ्यस्य एतावान्वै कामः उभे ह्येते एषणे एव इत्यवधारणात् कामनिमित्तपुत्रवित्तादिसम्बन्धनियमाभावमात्रम् न हि ततोऽन्यत्र गमनं व्युत्थानमुच्यते अतो न गार्हस्थ्य एव कुर्वत आसनमुत्पन्नविद्यस्य एतेन गुरुशुश्रूषातपसोरप्यप्रतिपत्तिर्विदुषः सिद्धा अत्र केचिद्गृहस्था भिक्षाटनादिभयात् परिभवाच्च त्रस्यमानाः सूक्ष्मदृष्टितां दर्शयन्त उत्तरमाहुः भिक्षोरपि भिक्षाटनादिनियमदर्शनाद्देहधारणमात्रार्थिनो गृहस्थस्यापि साध्यसाधनैषणोभयविनिर्मुक्तस्य देहमात्रधारणार्थमशनाच्छादनमात्रमुपजीवतो गृह एवास्त्वासनमिति न स्वगृहविशेषपरिग्रहनियमस्य कामप्रयुक्तत्वादित्युक्तोत्तरमेतत् स्वगृहविशेषपरिग्रहाभावे च शरीरधारणमात्रप्रयुक्ताशनाच्छादनार्थिनः स्वपरिग्रहविशेषभावेऽर्थाद्भिक्षुकत्वमेव शरीरधारणार्थायां भिक्षाटनादिप्रवृत्तौ यथा नियमो भिक्षोः शौचादौ च
तथा गृहिणोऽपि विदुषो कामिनोस्तु नित्यकर्मसु नियमेन प्रवृत्तिर्यावज्जीवादिश्रुतिनियुक्तत्वात् प्रत्यवायपरिहारायेति। एतन्नियोगाविषयत्वेन विदुषः प्रत्युक्तमशक्यनियोज्यत्वाच्चेति। यावज्जीवादिनित्यचोदनानर्थक्यमिति चेत् न अविद्वद्विषयत्वेनार्थवत्वात्। यत्तु भिक्षोः शरीरधारणमात्रप्रवृत्तस्य प्रवृत्तेर्नियतत्वं तत्प्रवृत्तेर्न प्रयोजकम्। आचमनप्रवृत्तस्य पिपासापगमवन्नान्यप्रयोजनार्थत्वमवगम्यते। न चाग्निहोत्रादीनां तद्वदर्थप्राप्तप्रवृत्तिनियतत्वोपपत्तिः। अर्थप्राप्तप्रवृत्तिनियमोऽपि प्रयोजनाभावेनुपपन्न एवेति चेत् न तन्नियमस्य पूर्वप्रवृत्तिसिद्धत्वात् तदतिक्रमे यत्नगौरवादर्थप्राप्तस्य व्युत्थानस्य पुनर्वचनाद्विदुषो मुमुक्षोः कर्तव्यत्वोपपत्तिः। अविदुषापि मुमुक्षुणा पारिव्राज्यं कर्तव्यमेव। तथा च शान्तो दान्तः इत्यादिवचनं प्रमाणम्। शमदमादीनां चात्मदर्शनसाधनानामन्याश्रमेष्वनुपपत्तेः। अत्याश्रमिभ्यः परमं पवित्रं प्रोवाच सम्यग्ऋषिसङ्घजुष्टम् इति च श्वेताश्वतरे विज्ञायते। न कर्मणा न प्रजया धनेन त्यागेनैके अमृतत्वमानशुः इति च कैवल्यश्रुतिः। ज्ञात्वा नैष्कर्म्यमाचरेत् इति च स्मृतेः। ब्रह्माश्रमपदे वसेत् इति च ब्रह्मचर्यादिविद्यासाधनानां च साकलेनात्याश्रमिषुपपत्तेर्गार्हस्थ्ये सम्भवात्। न च असम्पन्नं साधनं कस्यचिदर्थस्य साधनायालम्। यद्विज्ञानोपयोगीनि च गार्हस्थ्याश्रमकर्माणि तेषां परमफलमुपसंहृतं देवताप्ययलक्षणं संसारविषयमेव। यदि कर्मिण एव परमात्मविज्ञानमभविष्यत् संसारविषयस्यैव फलस्योपसंहारो नोपापत्स्यत। अंगफलं तदिति चेत् न तद्विरोध्यात्मवस्तुविषयत्वादात्मविद्यायाः निराकृतसर्वनामरूपकर्मपरमार्थात्मवस्तुविषयमात्मज्ञानममृतत्वसाधनम्। गुणफलसम्बन्धे हि निराकृतसर्वविशेषात्मवस्तुविषयत्वं ज्ञानस्य न प्राप्नोति। तच्चानिष्टम्। यत्र त्वस्य सर्वमात्मैवाभूत् इत्यधिकृत्य क्रियाकारकफलादिसर्वव्यवहारनिराकरणाद्विदुषः। तद्विपरीतस्याविदुषः यत्र हि द्वैतमिव भवति इत्युक्त्वा क्रियाकारकफलरूपस्य संसारस्य दर्शितत्वाच्च वाजसने ब्राह्मणे। तथेहापि देवताप्ययं संसारविषयं यत्फलमशनायादिमद्वस्त्वात्मकं तदुपसंहृत्य केवलं सर्वात्मकवस्तुविषयं ज्ञानममृतत्वाय वक्ष्यामीति प्रवर्तते। ऋणप्रतिबन्धश्चाविदुष एव मनुष्यपितृदेवलोकप्राप्तिं प्रति न विदुषः। सोऽयं मनुष्यलोकः पुत्रेणैव इत्यादिलोकत्रयसाधननियमश्रुतेः। विदुषश्च ऋणप्रतिबन्धाभावो दर्शित आत्मलोकार्थिनः किं प्रजया करिष्यामः इत्यादिना। तथा एतद्ध स्म वै तद्विद्वांस आहुर्ऋषयः कावशेयाः इत्यादि।
एतद्ध स्म वै तत्पूर्वे विद्वांसोऽग्निहोत्रं न जुहवाञ्चक्रुः इति च कौशितकिनाम् अविदुषस्तर्हि ऋणानपाकरणे पारिव्राज्यानुपपत्तिरिति चेत् न प्राग्गार्हस्थ्यप्रतिपत्तेर्ऋणित्वा सम्भवादधिकारानारूढोऽपि ऋणी चेत् स्यात् सर्वस्य ऋणित्वमित्यनिष्टं प्रसज्येत प्रतिपन्नगार्हस्थ्यसापि गृहाद्वनी भूत्वा प्रव्रजेद्यदि वेतरथा ब्रह्मचर्यादेव प्रव्रजेद्गृहाद्वा वनाद्वा इत्यात्मदर्शनसाधनोपायत्वेनेष्यत एव पारिव्राज्यम् यावज्जीवादिश्रुतीनामविद्वदमुमुक्षुविषये कृतार्थता छान्दोग्ये च केषाञ्चिद्द्वादशरात्रमग्निहोत्रं हुत्वा तत ऊर्ध्वं परित्यागः श्रूयते यत्त्वनधिकृतानां पारिव्राज्यमिति तन्न तेषां पृथगेव उत्सन्नाग्निरनग्निको वा इत्यादिश्रवणात् सर्वस्मृतिषु च अविशेषेण आश्रमविकल्पः प्रसिद्धः समुच्चयश्च यत्तु विदुषोऽर्थप्राप्तं व्युत्थानमित्यशास्त्रार्थत्वे गृहे वने वा तिष्ठतो न विशेष इति तदसत् व्युत्थानस्यैवार्थप्राप्तत्वान्नान्यत्रावस्थानं स्यात् अन्यत्रावस्थानस्य कामकर्मप्रयुक्तत्वं ह्यवोचाम तदभावमात्रं व्युत्थानमिति च यथा कामित्वं तु विदुषोऽत्यन्तमप्राप्तम् अत्यन्तमूढविषयत्वेनावगमात् तथा शास्त्रचोदितमपि कर्मात्मविदो प्राप्तं गुरुभारतयावगम्यते किमुत अत्यन्ताविवेकनिमित्तं यथा कामित्वं न ह्युन्मादतिमिरदृष्ट्युपलब्धं वस्तु तदपगमेऽपि तथैव स्यात् उन्मादतिमिरदृष्टिनिमित्तत्वादेव तस्य तस्मादात्मविदो व्युत्थानव्यतिरेकेण न यथा कामित्वं न चान्यत्कर्तव्यमित्येतत्सिद्धम् यत्तु विद्यां चाविद्यां च यस्तद्वेदोभयं सः इति न विद्यावतो विद्यया सहाविद्यापि वर्तत इत्ययमर्थः कस्तर्हि एकस्मिन् पुरुषे एतेन सह सम्बध्येयातामित्यर्थः यथा शुक्तिकायां रजतशुक्तिकाज्ञाने एकस्य पुरुषस्य दूरमेते विपरीते विशौचि अविद्याया च विद्येति ज्ञाता इति हि काठके तस्मान्न विद्यायां सत्यामविद्यायाः सम्भवोऽस्ति तपसा ब्रह्म विजिज्ञासस्व इत्यादिश्रुतेः तपादि विद्योत्पत्तिसाधनं गुरूपासनादि च कर्म अविद्यात्मकत्वादविद्योच्यते तेन विद्यामुत्पाद्य मृत्युं काममतितरति ततो निष्कामस्त्यक्तैषणो ब्रह्मविद्यया अमृतत्वमश्नुत इत्येतमर्थं दर्शनयन्नाह अविद्यया मृत्युं तीर्त्वा विद्ययामृतमश्नुते इति यत्तु पुरुषायुः सर्वं कर्मणैव व्याप्तं कुर्वन्नेवेह कर्माणि जिजीविषेच्छतं समाः इति तदविद्वद्विषयत्वेन परिहृतम् इतरथा असम्भवात् यत्तु वक्ष्यमाणमपि पूर्वोक्ततुल्यत्वात् कर्मण अविरुद्धमात्मज्ञानमिति तत्सविशेषनिर्विशेषात्मविषयतया प्रत्युक्तम् उत्तरत्र व्याख्याने च दर्शयिष्यामः।
अतः केवलनिष्क्रियब्रह्मात्मैकत्वविद्याप्रदर्शनार्थमुत्तरो ग्रन्थः आरभ्यते। आत्मा वा इदमेक एवाग्र आसीत्, नान्यत् किञ्चन मिषत्, स ईक्षत लोकान्नुसृज इति। आत्मेति। आत्मा आप्नोतेरतेरततेर्वा परः सर्वज्ञः सर्वशक्तिरशनायाद् सर्वसंसारधमवजितो नित्यत्यशुद्धबुद्धमुक्तस्वभावो जोजरोमरोमृतो भयोद्वयो वै। इदं यदुक्तं नामरूपकर्मभेदभिन्नं जगत् आत्मैव एकः अग्रे जगतः सृष्टेः प्राक् किं नेदानीं स एवैकः न कथं तर्हि आसीदित्युच्यते। यद्यपिदानीं स एवैकः तथाप्यस्ति विशेषः। प्रागुत्पत्तेः अव्याकृतनामरूपभेदमात्मभूतमात्मैकशब्दप्रत्ययगोचरं जगत् इदानीं व्याकृतनामरूपभेदत्वादनेकशब्दप्रत्ययगोचरमात्मैकशब्दप्रत्ययगोचरं चेति विशेषः। यथा सलिलात् पृथक् फेननामरूपव्याकरणात् प्राक् सलिलैकशब्दप्रत्ययगोचरमेव फेनम्। यदा सलिलात् पृथ् नामरूपभेदेन व्याकृतं भवति तदा सलिलं फेनं चेति अनेकशब्दप्रत्ययभाक् सलिलमेवेति चैकशब्दप्रत्ययभाक् च फेनं भवति। तद्वत् न अन्यत् किञ्चन न किञ्चिदपि मिषत् निमिषद्व्यापारवदितरद्वा। यथा सांख्यानामनात्मपक्षपाती स्वतन्त्रं प्रधानम्, यथा च काणादानामणवः न तद्वदिहान्यदात्मनः किञ्चिदपि वस्तु विद्यते। किं तर्हि आत्मैवैक आसीदित्यभिप्रायः। सः सर्वज्ञस्वाभाव्यात् आत्मा एक एव सन् ईक्षत। ननु प्रागुत्पत्तेरकार्यकरणत्वात् कथमीक्षितवान्। नायं दोषः सर्वज्ञस्वाभाव्यात्। तथा च मन्त्रवर्णः अपानिपादो जवनो गृहीता इत्यादिः केनाभिप्रायेणेत्याह लोकान् अम्भः प्रभृतीन् प्राणिकर्मफलोपभोगस्थानभूतान्नुसृजैसृजेऽहम् इति। स इमान् लोकान् सृजत। अम्भो मरीचिर्मरमापोदोम्भः परेण दिवं द्यौः प्रतिष्ठान्तरिक्षं मरीचयः पृथिवी मरो य अध्स्तात् आपः। एवमीक्षित्वा आलोच्य सः आत्मा इमान् लोकान् असृजत सृष्टवान्। यथेह बुद्धिमांस्तक्षादिः एवं प्रकारां प्रासादादीन् सृजे इति क्षित्वा ईक्षानन्तरं प्रासादादीन् सृजति। तद्वत् ननु सोपादानस्तक्षादिः प्रासादादीन् सृजतीति युक्तम्। निरुपादानस्त्वात्मा कथं लोकान् सृजतीति नैष दोषः। सलिलफेनस्थानीये आत्मभूते नामरूपे अव्याकृते आत्मैकशब्दवाच्ये व्याकृतफेनस्थानीयस्य जगतः उपादानभूते सम्भवतः। तस्मादात्मभूतनामरूपोपादानभूतः सन् सर्वज्ञो जगन्निर्मिमीते इत्यविरुद्धम्। अथवा विज्ञानवान् यथा मायावी निरुपादानः आत्मानमेव आत्मान्तरत्वेन आकाशेन गच्छन्तमिव निर्मिमीते, तथा सर्वज्ञो देवः सर्वशक्तिर्महामायः आत्मानमेव आत्मान्तरत्वेन जगद्रूपेण निर्मिमीते इति युक्ततरम्।
एवं च सति कार्यकारणोभयासद्वाद्यादिपक्षाश्च न प्रसज्जन्ते सुनिराकृताश्च भवन्ति। तान् लोकान् सृजतेत्याह अम्भो मरीचिर्मरमापः इति। आकाशादिक्रमेण अण्डमुत्पाद्य अम्भः प्रभृतीन् लोकान् सृजत। तत्र अम्भः प्रभृतीन् स्वयमेव व्याचष्टे श्रुतिः। अधः ततम्भः शब्दवाच्यो लोकः परेण दिवं द्युलोकात् परेण परस्तात् सोऽम्भः शब्दवाच्यः अम्भो भरणात्। द्यौः प्रतिष्ठा आश्रयः तस्याम्भसो लोकस्य। द्युलोकादस्तात् अन्तरिक्षं यत् तत् मरीचयः। एकोऽपि अनेकस्थानभेदत्वाद् बहुवचनभाक् मरीचय इति मरीचिभिर्वा रश्मिभिः सम्बन्धात्। पृथिवी मरः म्रियन्ते अस्मिन् भूतानीति। याः अधस्तात् पृथिव्याः ताः आपः उच्यन्ते आप्नोतेः लोकाः। यद्यपि पञ्चभूतात्मकत्वं लोकानां तथापि अबाहुल्यात् अब्नामभिरेव अम्भो मरीचिर्मरमापः इत्युच्यन्ते। स ईक्षते मे नु लोका लोकपालान्नु सृज इति। सोऽद्य एव पुरुषं समुद्धृत्यामूर्छयत्। सर्वप्राणिकर्मफलोपादानाधिष्ठानभूतांश्चतुरो लोकान् सृष्ट्वा सः ईश्वरः पुनरेव ईक्षत। इमे नो तु अम्भः प्रभृतयः मया सृष्टा लोकाः परिपालयितृवर्जिता विनश्येयुः। तस्मादेषां रक्षणार्थं लोकपालान् लोकानां पालयितुं नु सृजेऽहम् इति। एवमीक्षित्वा सः अद्य एव अप्रधानेभ्य एव पञ्चभूतेभ्यः येभ्योऽम्भः प्रभृतीन् सृष्टवान् तेभ्य एवेत्यर्थः। पुरुषं पुरुषाकारं शिरः पाण्यादिमन्तं समुद्धृत्य अद्भ्यः समुपादाय मृत्पिण्डमिव कुलालः पृथिव्याः अमूर्छयत् मूर्छितवान् सम्पिण्डितवान् स्वावयवसंयोजनेनेत्यर्थः। तमभ्यतपत्तस्याभितप्तस्य मुखं यथाण्डं मुखाद्वाग्वाचोऽग्निर्नासिके निरभिद्येतां नासिकाभ्यां। प्राणः प्राणाद्वायुरक्षिणी निरभिद्येतामक्षिभ्यां। चक्षुश्चक्षुष आदित्यः कर्णौ निरभिद्येताम्। कर्णाभ्यां श्रोत्रं श्रोत्राद्दिशस्तु निरभिद्यत। त्वचो लोमानि लोमभ्य ओषधिवनस्पतयो हृदयं निरभिद्यत। हृदयान्मनो मनसश्चन्द्रमा नाभिर्निरभिद्यत। नाभ्या अपानोपानान्मृत्युः शिश्नं निरभिद्यत। शिश्नाद्रेतो रेतस आपः इति प्रथमः खण्डः। तं पिण्डं पुरुषविधमुद्दिश्य अभ्यतपत्। तदभिध्यानं सङ्कल्पं कृतवानित्यर्थः। यस्य ज्ञानमयं तपः इत्यादिश्रुतेः। तस्य अभितप्तस्य ईश्वरसङ्कल्पेन तपसाभितप्तस्य पिण्डस्य मुखं निरभिद्यत। मुखाकारं सुशिरमजायत। यथा पक्षिणः अण्डं निर्भिद्यते एवम्। तस्माच्च निर्भिन्नात् मुखात् वाक्करणमिन्द्रियं निरवर्तत। तदधिष्ठाता अग्निः ततो वाचः लोकपालः। तथा नासिके निरभिद्येताम्। नासिकाभ्यां प्राणः प्राणाद्वायुः
इति सर्वत्राधिष्ठानं करणं देवता च त्रयं क्रमेण निर्भिन्नमिति। अक्षिणी कर्णौ त्वक् हृदयमन्तःकरणाधिष्ठानं मनः अन्तःकरणं नाभिः सर्वप्राणबन्धनस्थानम्। अपानसंयुक्तत्वात् अपान इति पायविन्द्रियमुच्यते तस्मात् तस्याधिष्ठात्री देवता मृत्युः। यथा अन्यत्र तथा शिश्नं निरभिद्यत प्रजननेन्द्रियस्थानम्। इन्द्रियं रेतः रेतो विसर्गार्थत्वात् सः रेतसोच्यते। रेतस आपः इति प्रथमखण्डभाष्यम्। द्वितीयः खण्डः ता एता देवताः सृष्टा अस्मिन्महत्यर्णवे प्रापतंस्तमशनाया पिपासाभ्यामन्ववाजत्ता। एनमब्रुवन्नायतनं नः प्रजानीहि यस्मिन् प्रतिष्ठिता अन्नमदामेति। ता एता अग्न्यादयो देवताः लोकपालत्वेन संकल्प्य सृष्टा ईश्वरेण अस्मिन् संसारार्णवे संसारसमुद्रे महति अविद्याकामकर्मप्रभवदुःखोदके तीव्ररोगजरामृत्युमहाग्राहे अनादौ अनन्ते अपारे निरालम्बे विषयेन्द्रियजनित्सुखलवलक्षणविश्रामे पञ्चेन्द्रियार्थतृन्मारुतविक्षुभोत्थितानर्थशतमहोर्मौ महारौरवाद्यनेकनिरयगतः हेत्यादिकुजिताक्रोशनोद्भूतमहारवे सत्यार्जवदानदयाहिंसा शमदमधृत्याध्यात्मगुणपाथेयपूर्णज्ञानोडुपे सत्सङ्गसर्वत्यागमार्गे मोक्षतीरे एतस्मिन् महत्यर्णवे प्रापतन् पतितवत्यः। तस्मादज्ञादिदेवताप्ययलक्षणापि या गतिर्व्याख्याता ज्ञानकर्मसमुच्चयानुष्ठानफलभूता सापि नालं संसारदुःखोपशमायेत्ययं विवक्षितोऽर्थोऽत्र। यत एवं तस्मादेवं विदित्वा परं ब्रह्म आत्मा आत्मनः सर्वभूतानां च यो वक्ष्यमाणविशेषणः प्रकृतश्च जगदुत्पत्तिस्थितिसंहारहेतुत्वेन स सर्वसंसारदुःखोपशमनाय वेदितव्यः। तस्मात् एष पन्था एतत्कर्मैतद्ब्रह्मैतत्सत्यं यदेतत्परब्रह्मात्मज्ञानम् नान्यः पन्था विद्यते यनाय इति मन्त्रवर्णात्। तं स्थानकरणदेवतोत्पत्तिबीजभूतं पुरुषं प्रथमोत्पादितं पिण्डमात्मानम् अशनाया पिपासाभ्याम् अन्ववार्जत् अनुगमितवान् संयोजितवानित्यर्थः। तस्य कारणभूतस्य अशनायादिदोषवत्वात् तत्कार्यभूतानामपि देवतानामशनायादिमत्वम्। ताः ततः अशनाया पिपासाभ्यां पीड्यमानाः एनं पितामहं स्रष्टारम् अब्रुवन् उक्तवत्यः। आयतनम् अधिष्ठानं नः अस्मभ्यं प्रजानीहि विधत्स्व। यस्मिन् आयतने प्रतिष्ठिताः समर्थाः सत्यः अन्नम् अदाम भक्षयाम इति। ताभ्यो गामानयत्ता अब्रुवन्न वै नोऽयमलमिति। ताभ्योऽश्वमानयत्ता अब्रुवन्न वै नोऽयमलमिति। एवमुक्त ईश्वरः ताभ्यः देवताभ्यः गां गवाकृतिविशिष्टं पिण्डं ताभ्य एवाद्भ्यः पूर्ववत्पिण्डं समुद्धृत्य मूर्छयित्वा आनयत् दर्शितवान्। ताः पुनः गवाकृतिं दृष्ट्वा अब्रुवन्।
न वैनः अस्मदर्थम् अधिष्ठाय अन्नमत्तुम् अयं पिण्डः अलं न वै अलं पर्याप्तः अत्तुं न योग्य इत्यर्थः। गवि प्रत्याख्याते तथैव ताभ्यः अश्वम् आनयत्। ता अब्रुवन् न वै नोऽयमलमिति पूर्ववत्। ताभ्यः पुरुषमानयत्ता अब्रुवन् सुकृतं बतेति पुरुषो वाव सुकृतं। ता अब्रवीद्यथायतनं प्रविशतेति। सर्वप्रत्याख्याने ताभ्यः पुरुषमानयत् स्वयोनिभूतम्। ताः स्वयोनीन् पुरुषं दृष्ट्वा अखिन्नाः सत्यः सोकृतं शोभनं कृतम् इदमधिष्ठानं बत इति अब्रुवन्। तस्मात् पुरुषो वाव पुरुष एव सुकृतम्। सर्वपुण्यकर्महेतुत्वात् स्वयं वा स्वेनैवात्मना स्वमायाभिः कृतत्वात् सुकृतमित्युच्यते। ताः देवताः ईश्वरः अब्रवीत् इष्टमासामिदमधिष्ठानमिति मत्वा सर्वे हि स्वयोनिषु रमन्ते। अतः यथायतनं यस्य यत् वदनादिक्रियायोग्यमायतनं तत् प्रविशत इति। अग्निर्वाग्भूत्वा मुखं प्राविशद्वायुः प्राणो भूत्वा नासिके प्राविशदादित्यश्चक्षुर्भूत्वाक्षिणी प्राविशद्दिशः श्रोत्रं भूत्वा कर्णौ प्राविशन्नोषधिवनस्पतयो लोमानि भूत्वा त्वचं प्राविशंश्चन्द्रमा मनो भूत्वा हृदयं प्राविशं मृत्युरपानो भूत्वा नाभिं प्राविशदापो रेतो भूत्वा शिश्नं प्राविशन्। तथास्त्वित्यनुज्ञां प्रतिलभ्येश्वरस्य नगर्यामिव बलाधिकृतादयः अग्निः वागभिमानी वागेव भूत्वा स्वयोनीन् मुखं प्राविशत् तथोक्तार्थमन्यत्। वायुर्नासिके आदित्योक्षिणी दिशः कर्णौ ओषधिवनस्पतयस्त्वचं चन्द्रमा हृदयं मृत्युर्नाभिम् आपः शिश्नं प्राविशन्। तमशनाया पिपासे अब्रूतामावाभ्यामभिप्रजानीहीति। ते अब्रवीदेतास्वेव वां देवतास्वा भजाम्येतासु भागिन्यौ करोमीति। तस्माद्यस्यै कस्यै च देवतायै हविर्गृह्यते भागिन्यावेवास्यामशनाया पिपासे भवतः। एवं लब्धाधिष्ठानासु देवतासु निरधिष्ठाने सत्यौ अशनाया पिपासे तम् ईश्वरम् अब्रूताम् उक्तवत्यौ आवाभ्यामधिष्ठानम् अभिप्रजानीहि चिन्तय विधत्स्वेत्यर्थः। स ईश्वर एवमुक्तः ते अशनाया पिपासे अब्रवीत्। न हि युवयोर्भावरूपत्वाच्चेतनावद्वस्त्वनाश्रित्य अन्नात्कृत्वं सम्भवति। तस्मादेतास्वेव अज्ञाद्यासु वां युवां देवतासु अध्यात्माधिदेवतासु आभजामि वृत्तिसंविभागेनानुगृह्णामि। एतासु भागिन्यौ यद्देवत्यो यो भागो हविरादिलक्षणः स्यात् तस्यास्तेनैव भागेन भागिन्यौ भागवत्यौ वां करोमीति। सृष्ट्यादावीश्वर एवं व्यदधाद्यस्मात् तस्मातिदानीमपि यस्यै कस्यै च देवताय अर्थाय हविर्गृह्यते चरुपुरोडाशादिलक्षणं भागिन्यौ एव भागवत्यावेव अस्यां देवतायामशनाया पिपासे भवतः।
इति द्वितीयखण्डभाष्यम्। तृतीयः खण्डः स ईक्षते मे नु लोकाश्च लोकपालाश्चान्नमेभ्यः सृज इति। सः एवमीश्वरः ईक्षत। कथम्? इमे नु लोकाश्च लोकपालाश्च मया सृष्टाः अशनायापिपासाभ्यां च संयोजिताः। अतो नैषां स्थितिरन्नमन्तरेण तस्मात्तन्नं येभ्यः लोकपालेभ्यः सृजे इति। एवं हि लोके ईश्वराणामनुग्रहे निग्रहे च स्वातन्त्र्यं दृष्टं स्वेषु तद्वन्महेश्वरस्यापि सर्वेश्वरत्वात् सर्वां प्रति निग्रहे अनुग्रहे च स्वातन्त्र्यमेव सोपोऽभ्यतपत्ताभ्योऽभितप्ताभ्यो मूर्तिरजायत। या वै सा मूर्तिरजायतान्नं वै तत्। सः ईश्वरः अन्नं सिसृक्षुः त एव पूर्वोक्ता अपः उद्दिश्य अभ्यतपत्। ताभ्यः अभितप्ताभ्यः उपादानभूताभ्यः मूर्तिः घनरूपं धारणसमर्थं चराचरलक्षणम् अजायत उत्पन्नम्। अन्नं वै तत् मूर्तिरूपं या वै सा मूर्तिरजायत। तदेनदभिसृष्टं पराङ्त्यजिघांसत्तद्वाचा जिघृक्षत्तन्नाशक्नोद्वाचा ग्रहीतुम्। स यद्धैनद्वाचा ग्रहायिष्यदभिव्याहृत्य हैवान्नमतृप्स्यत्। तत्प्राणेन जिघृक्षत्तन्नाशक्नोत् प्राणेन ग्रहीतुम्। स यद्धैनत्प्राणेन ग्रहायिष्यदभिप्राण्य हैवान्नमतृप्स्यत्। तच्चक्षुषा जिघृक्षत्तन्नाशक्नोच्चक्षुषा ग्रहीतुम्। स यद्धैनच्चक्षुषा ग्रहायिष्यद्दृष्ट्वा हैवान्नमतृप्स्यत्। तच्छ्रोत्रेण जिघृक्षत्तन्नाशक्नोच्छ्रोत्रेण ग्रहीतुम्। स यद्धैनच्छ्रोत्रेण ग्रहायिष्यच्छ्रुत्वा हैवान्नमतृप्स्यत्। तत्त्वचा जिघृक्षत्तन्नाशक्नोत्त्वचा ग्रहीतुम्। स यद्धैनत्वचा ग्रहायिष्यत् स्पृष्ट्वा हैवान्नमतृप्स्यत्। तन्मनसा जिघृक्षत्तन्नाशक्नोन्मनसा ग्रहीतुम्। स यद्धैनन्मनसा ग्रहायिष्यद्ध्यात्वा हैवान्नमतृप्स्यत्। तच्छिष्णेन जिघृक्षत्तन्नाशक्नोच्छिष्णेन ग्रहीतुम्। स यद्धैनच्छिष्णेन ग्रहायिष्यद्विसृज्य हैवान्नमतृप्स्यत्। तदपानेन जिघृक्षत्तदावयत्। सैषोऽन्नस्य ग्रहो यद्वायुरन्नायुर्वा एष यद्वायुः। तदेन तन्नं लोकलोकपालान्नार्थ्यभिमुखी सृष्टं सत्। यथा मूषकादिर्मार्जारादिगोचरे सन् मम मृत्युरन्नाद इति मत्वा परागच्छतीति पराङ् पराक्सत् अत्तूनातीत्य अजिघांसत् अतिगन्तुमैच्छत्। पलायितुं प्रारभतेत्यर्थः। तमन्नाभिप्रायं मत्वा स लोकलोकपालसङ्घातकार्यकरणलक्षणः पिण्डः प्रथमजत्वादन्यांश्चान्नादानपश्यन्। तत्-अन्नं वाचा वदनव्यापारेण अजिघृक्षत् ग्रहीतुमैच्छत्। तत्-अन्नं नाशक्नोत् न समर्थोऽभवत् वाचा वदनक्रियया ग्रहीतुम् उपादातुम्। सः प्रथमजः शरीरी यत् यदि येनत् वाचा अग्रहायिष्यत् गृहीतवान् स्यात् अन्नम्। सर्वोऽपि लोकः तत्कार्यभूतत्वात् अभिव्याहृत्य हैव अन्नम् अतृप्स्यत् तृप्तो भविष्यत्। न चैतदस्ति। अतो नाशक्नोद्वाचा ग्रहीतुमित्यवगच्छामः पूर्वजोऽपि समानमुत्तरम्।
तत्प्राणेन तच्चक्षुषा तच्छ्रोत्रेण तत्त्वचा तन्मनसा तच्छिष्णेन तेन करणव्यापारेण अन्नं ग्रहीतुमशक्नुवन् पश्चात् अपानेन वायुना मुखच्छिद्रेण तत् अन्नम् अजिघृक्षत्। तदावयत् तदन्नमेवं जग्राह अशितवान्। तेन स एषः अपानवायुः अन्नस्य ग्राहः अन्नग्राहक इत्येतत्। यद्वायुः यो वायुरन्नायुः अन्नबन्धनोऽन्नजीवनो वै प्रसिद्धः स एष यो वायुः। स ईक्षता कथमन्विदं मद्रुते स्यादिति स ईक्षता कतरेण प्रपद्या इति स ईक्षत यदि वाचाभिव्याहृतं यदि प्राणेनाभिप्राणितं यदि चक्षुषा दृष्टं यदि श्रोत्रेण श्रुतं यदि त्वचा स्पृष्टं यदि मनसा ध्यातम् यद्यपानेनाभ्यपानितं यदि शिश्नेन विसृष्टमथ कोऽहमिति। सः एवं लोकलोकपालसङ्घातस्थितिम् अन्ननिमित्तां कृत्वा पुरपौरतत्पालयितृस्थितिसमां स्वामिव ईक्षत। कथं नु केन प्रकारेण नु इति वितर्कयन्। इदं मद्रुते मामन्तरेण पुरस्वामिनम्। यदिदं कार्यकरणसङ्घातकार्यं वक्ष्यमाणं कथं नु खलु मामन्तरेण स्यात् परार्थं सत्। यदि वाचाभिव्याहृतमित्यादि केवलमेव वाग्व्यवहरणादि तन्निरर्थकं न कथञ्चन भवेत् बलिस्तुत्यादिवत्। पौरबन्द्यादिभिः प्रयुज्यमानं स्वाम्यर्थं सत्स्वामिनमन्तरेण असत्येव स्वामिनि तद्वत्। तस्मान्मया परेण स्वामिना अधिष्ठात्रा कृताकृतफलसाक्षिभूतेन भोक्त्रा भवितव्यं पुरस्यैव राज्ञा। यदि नामैतत्संहतकार्यस्य परार्थत्वं परार्थिनं मां चेतनं त्रातारमन्तरेण भवेत्। पुरपौरकार्यमिव तत्स्वामिनम्। अथ कोऽहं किं स्वरूपः कस्य वा स्वामी। यद्यहं कार्यकरणसङ्घातमनुप्रविश्य वागाद्यभिव्याहृतादिफलं नोपलभेय राजेव पुरमाविश्याधिकृतपुरुषकृताकृतादिलक्षणं न कश्चिन्मामयं सन्नेवं रूपश्च इत्यधिगच्छेद्विचारयेत्। विपर्यये तु योऽयं वागाद्यभिव्याहृतादिदमिति वेद स सन्वेदनरूपश्च इत्यधिगन्तव्योऽहं स्याम्। यदर्थमिदं संहतानां वागादीनामभिव्याहृतादि यथा स्तम्भकुड्यादीनां प्रासादादिसंहतानां स्वावयवैरसंहतपरार्थत्वं तद्वदिति। एवमीक्षित्वा अतः कतरेण प्रपद्या इति। प्रपदं च मूर्धा च अस्य सङ्घातस्य प्रवेशमार्गौ। अनयोः कतरेण मार्गेणेदं कार्यकरणसङ्घातलक्षणं पुरं प्रपद्ये इति। स एतमेव सीमानं विदार्यैतया द्वारा प्रापद्यत। सैषा विद्रुतिर्नाम द्वास्तदेतन्नान्दनं। तस्य त्रय आवसथास्त्रयः स्वप्न अयमावसथोऽयमावसथोऽयमावसथ इति। एवमीक्षित्वा न तावन्मद्भृत्यस्य प्राणस्य मम सर्वार्थाधिकृतस्य प्रवेशमार्गेण प्रपदाभ्यामधः प्रपद्ये। किं तर्हि
पारिशेष्यादस्य मूर्धानं विदार्य प्रपद्ये इति लोक इव ईक्षितकारीय सृष्टीश्वरः स एतमेव मूर्ध्सीमानं केशविभागावसानं विदार्य छिद्रं कृत्वा एतया द्वारा मार्गेण इमं कार्यकारणसङ्घातं प्रापद्यत प्रविवेश। सेयं हि प्रसिद्धा द्वाः मूर्ध्नि तैलादिधारणकाले अन्तस्तद्रसादिसंवेदनात् सैषा विद्रुतिः विदारितत्वाद्विद्रुतिर्नाम प्रसिद्धा द्वाः। इतराणि तु श्रोत्रादिद्वाराणि भृत्यादिस्थानीयसाधारणमार्गत्वान्न समृद्धीनि नानन्दहेतूनि। इदं तु द्वारं परमेश्वरस्यैव केवलस्येति। तदेतत् नान्दनं नन्दनमेव। नान्दनमिति दैर्घ्यं छान्दसं। नन्दत्यनेन द्वारेण गत्वा परस्मिन् ब्रह्मणीति। तस्यैवं सृष्ट्वा प्रविष्टसेनेन जीवेनात्मना राज्ञा इव पुरम्। त्रय आवसथाः। जागरितकाले इन्द्रियस्थानं दक्षिणं चक्षुः। स्वप्नकाले अन्तर्मनः। सुषुप्तिकाले हृदयाकाश इत्येते। वक्ष्यमाणा वा त्रय आवसथाः। पितृशरीरं मातृगर्भाशयः स्वं च शरीरमिति। त्रयः स्वप्न जाग्रत्स्वप्नसुषुप्त्याख्याः। ननु जागरितं प्रबोधरूपत्वान्न स्वप्नः। नैवं स्वप्न एव। कथं? परमार्थस्वात्मप्रबोधाभावात् स्वप्नवदसद्वस्तुदर्शनाच्च अयमेव आवसथश्चक्षुर्दक्षिणं प्रथमः। मनोन्तरं द्वितीयः। हृदयाकाशस्तृतीयः। अयमावसथः इत्युक्तानुकीर्तनमेव। तेषु ह्ययमावसथेषु पर्यायेणात्मभावेन वर्तमानो विद्यया दीर्घकालं गाढं प्रसुप्तः स्वाभाविक्या न प्रबुध्यतेनेकशतसहस्रानर्थसन्निपातजदुःखमुद्गराभिघातानुभवैरपि स जातो भूतान्यभिव्यैख्यत्किमिहान्यं वावदिशदिति। स एतमेव पुरुषं ब्रह्म ततममपश्यदिदमदर्शमिति। स जातः शरीरे प्रविष्टो जीवात्मना भूतानि अभिव्यैख्यत् व्याकरोत्। स कदाचित्परमकारुणिकेन आचार्येणात्मज्ञानप्रबोधकृच्छब्दिकायां वेदान्तमहाभेर्यां तत्कर्णमूले ताड्यमानायाम् एतमेव सृष्ट्यादिकर्तृत्वेन प्रकृतं पुरुषं पुरी शयानमात्मानं ब्रह्म बृहत् ततमं तकारेणैकेन लुप्तेन तततमं व्याप्ततमं परिपूर्णमाकाशवत् प्रत्यबुध्यत अपश्यत्। कथम्? इदं ब्रह्म मम आत्मनः स्वरूपमदर्शं दृष्टवानस्मि। अहो इति विचारणार्था प्लुतिः पूर्वम्। तस्मादिदन्द्रो नामेदन्द्रो ह वै नाम तमिदन्द्रं सन्तमिन्द्र इत्याचक्षते परोक्षेण। परोक्षप्रिया इव हि देवाः परोक्षप्रिया इव हि देवाः इति तृतीयः खण्डः। यस्मादिदमित्येव यत्साक्षादपरोक्षाद्ब्रह्म सर्वान्तरमपश्यत् न परोक्षेण तस्मादिदं पश्यतीति इदन्द्रो नाम परमात्मा। इदन्द्रो ह वै नाम प्रसिद्धो लोके ईश्वरः। तम् एवम् इदन्द्रं सन्तम् इन्द्र इति परोक्षेण परोक्षाभिधानेन आचक्षते ब्रह्मविदः संव्यवहारार्थं पूज्यतमत्वात् प्रत्यक्षनामग्रहणभयात्।
तथा हि परोक्षप्रियाः परोक्षनामग्रहणप्रिया इव एव हि यस्मात् देवाः किमुत सर्वदेवानामपि देवो महेश्वरः। द्विर्वचनं प्रकृताध्यायपरिसमाप्त्यर्थम् इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ ऐतरेयोपनिषद्भाष्ये प्रथमोऽध्यायः इति तृतीयखण्डभाष्यम्। द्वितीयः अध्यायः चतुर्थः खण्डः। अस्मिन्नध्याये एष वाक्यार्थः जगदुत्पत्तिस्थितिप्रलयकृदसंसारी सर्वज्ञः सर्वशक्तिः सर्ववित् सर्वमिदं जगत्स्वतोऽन्यद्वस्त्वन्तरमनुपादायैव आकाशादिक्रमेण सृष्ट्वा स्वात्मप्रबोधनार्थं सर्वाणि च प्राणादिमच्छरीराणि स्वयं प्रविवेश प्रविश्य च स्वमात्मानं यथाभूतमिदं ब्रह्मास्मीति साक्षात् प्रत्यबुध्यत। तस्मात् स एव सर्वशरीरेष्वेक एवात्मा नान्य इति। अन्योऽपि स म आत्मा ब्रह्मास्मीत्येवं विद्यात् इति। आत्मा वा इदमेक एवाग्र आसीत् ब्रह्म ततमम् इति चोक्तम्। अन्यत्र च सर्वगतस्य सर्वात्मनो वालाग्रमात्रमप्यप्रविष्टं नास्तीति कथं सीमानं विदार्य प्रापद्यत पिपीलिकेव सुशिरम् नन्वत्यल्पमिदं चोद्यम्। बहु चात्र चोदयितव्यम्। अकरणः सन्नीक्षत अनुपादाय किञ्चिल्लोकानसृजत अद्भ्यः पुरुषं समुद्धृत्यामूर्छयत्। तस्याभिध्यानान्मुखादि निर्भिन्नं मुखादिभ्यश्चाज्ञादयो लोकपालाः तेषां चाशनायादिसंयोजनं तदायतनप्रार्थनं तदर्थं गवादिप्रदर्शनं तेषां च यथायतनप्रवेशनं सृष्टसान्नस्य पलायनं वागादिभिस्तज्जिघृक्षेति। एतत्सर्वं सीमाविदारणप्रवेशसममेव। अस्तु तर्हि सर्वमेवेदमनुपपन्नं न अत्रात्मावबोधमात्रस्य विवक्षितत्वात् सर्वोऽयमर्थवाद इत्यदोषः। मायाविवद्वा महामायावी देवः सर्वज्ञः सर्वशक्तिः सर्वमेतच्चकार सुखावबोधप्रतिपत्त्यर्थं लोकवदाख्यायिकादिप्रपञ्च इति युक्ततरः पक्षः। न हि सृष्ट्याख्यायिकादिपरिज्ञानात् किञ्चित् फलमिष्यते। ऐकात्म्यस्वरूपपरिज्ञानात् तु अमृतत्वं फलं सर्वोपनिषत्प्रसिद्धम्। स्मृतिषु च गीताद्यासु समं सर्वेषु भूतेषु तिष्ठन्तं परमेश्वरम् इत्यादिना। ननु त्रय आत्मानो भोक्ता कर्ता संसारी जीव एकः सर्वलोकशास्त्रप्रसिद्धः। अनेकप्राणिकर्मफलोपभोगयोग्यानेकाधिष्ठानवल्लोकदेहनिर्माणेन लिङ्गेन यथाशास्त्रप्रदर्शितेन पुरप्रासादादिनिर्माणलिङ्गेन तद्विषयकौशलज्ञानवांस्तत्कर्ता तक्षादिरिव ईश्वरः सर्वज्ञो जगतः कर्ता। द्वितीयश्चेतन आत्मा अवगम्यते। यतो वाचो निवर्तन्ते नेति नेति इत्यादिशास्त्रप्रसिद्ध औपनिषदः पुरुषस्तृतीयः। एवमेते त्रय आत्मानोऽन्योन्यविलक्षणाः। तत्र कथमेक एवात्मा अद्वितीयः असंसारीति ज्ञातुं शक्यते। तत्र जीव एव तावत् कथं ज्ञायते।
नन्वेवं ज्ञायते श्रोता मंता द्रष्टा आदेष्टा घोष्टा विज्ञाता प्रज्ञातेति। ननु विप्रतिषिद्धं ज्ञायते यः श्रवणादिकर्तृत्वेन अमतो मंता अविज्ञातो विज्ञाता इति च। तथा न मतेर्मन्तारं मन्वीथा न विज्ञातेर्विज्ञातारं विजानीयाः इत्यादि च। सत्यं विप्रतिषिद्धं यदि प्रत्यक्षेण ज्ञायेत सुखादिवत् प्रत्यक्षज्ञानं च निवार्यते न मतेर्मन्तारम् इत्यादिना। ज्ञायते तु श्रवणादिलिङ्गेन। तत्र कुतो विप्रतिषेधः? ननु श्रवणादिलिङ्गेनापि कथं ज्ञायते? यावता यदा शृणोत्यात्मा श्रोतव्यं शब्दम् तदा तस्य श्रवणक्रिययैव वर्तमानत्वान्मननविज्ञानक्रिये न सम्भवत आत्मनि परत्र वा। तथा अन्यत्रापि मननादिक्रियासु श्रवणादिक्रियाश्च स्वविषयेष्वेव न हि मन्तव्यादन्यत्र मन्तुः मननक्रिया सम्भवति। ननु मनसः सर्वमेव मन्तव्यं सत्यमेवं। तथापि सर्वमपि मन्तव्यं मन्तारमन्तरेण न मन्तुं शक्यम्। यद्येवं किं स्यात्? इदमत्र स्यात् सर्वस्य योऽयं मन्ता स मन्तैवेति न स मन्तव्यः स्यात्। न च द्वितीयो मन्तुर्मन्तास्ति। यदा स आत्मनैव मन्तव्यः तदा येन च मन्तव्य आत्मा आत्मना। यश्च मन्तव्य आत्मा तौ द्वौ प्रसज्येयाताम्। एक एव आत्मा द्विधा मन्तृमन्तव्यत्वेन द्विषकली भवेद्वंशादिवत् उभयथाप्यनुपपत्तिरेव। यथा प्रदीपयोः प्रकाश्यप्रकाशकत्वानुपपत्तिः समत्वात् तद्वत् न च मन्तुर्मन्तव्ये मननव्यापारशून्यः कालेस्त्यात्ममननाय यदापि लिङ्गेनात्मानं मनुते मन्ता तदापि पूर्ववदेव लिङ्गेन मन्तव्य आत्मा। यश्च तस्य मन्ता तौ द्वौ प्रसज्येयाताम्। एक एव वा द्विधेति पूर्वोक्तो दोषः। न प्रत्यक्षेण नाप्यनुमानेन ज्ञायते चेत् कथमुच्यते स म आत्मेति विद्यात् इति। कथं वा श्रोता मन्तेत्यादि? ननु श्रोतृत्वादिधर्मवानात्मा अश्रोतृत्वादि च प्रसिद्धमात्मनः। किमत्र विषमं पश्यसि? यद्यपि तव न विषमं तथापि मम तु विषमं प्रतिभाति। कथं? यदा सौ श्रोता तदा न मन्ता, यदा मन्ता तदा न श्रोता। तत्रैवं सति पक्षी श्रोता मन्ता, पक्षी न श्रोता नापि मन्ता। तथा अन्यत्रापि च यदैवं तदा श्रोतृत्वादिधर्मवानात्मा अश्रोतृत्वादिधर्मवान् वेति संशयस्थाने कथं तव न वैषम्यम्? यदा देवदत्तो गच्छति तदा न स्थाता गन्तैव। यदा तिष्ठति न गन्ता स्थातैव। तदस्य पक्ष एव गन्तृत्वं स्थातृत्वं च न नित्यं गन्तृत्वं स्थातृत्वं वा। तद्वत् तथैवात्र काणादादयः पश्यन्ति।
पक्षप्राप्तेनैव श्रोतृत्वादिना आत्मोच्यते श्रोता मन्तेत्यादिवचनात्। संयोगजत्वमयोगपद्यं च ज्ञानस्य ह्याचक्षते दर्शयन्ति च अन्यत्र मना अभूवं नादर्शम् इत्यादि युगपज्ज्ञानानुत्पत्तिर्मनसो लिङ्गमिति च न्याय्यम्। भवत्वेवं किं तव नष्टं यद्येवं स्यात् अस्त्वेवं तवेष्टं चेत् श्रुत्यर्थस्तु न संभवति। किं न श्रोता मन्तेत्यादिश्रुत्यर्थः न श्रोता न मन्तेत्यादिवचनात्। ननु पाक्षिकत्वेन प्रत्युक्तं त्वया न नित्यमेव श्रोतृत्वाद्यभ्युपगमात्। न हि श्रोतुः श्रुतेर्विपरिलोपो विद्यते इत्यादिश्रुतेः। एवं तर्हि नित्यमेव श्रोतृत्वाद्यभ्युपगमे प्रत्यक्षविरुद्धा युगपज्ज्ञानोत्पत्तिः अज्ञानाभावश्चात्मनः कल्पितः स्यात्। तच्चानिष्टमिति नोभयदोषोपपत्तिः आत्मनः श्रुत्यादिश्रोतृत्वादिधर्मवत्वश्रुतेः अनित्यानां मूर्तानां च चक्षुरादीनां दृष्ट्याद्यनित्यमेव संयोगवियोगधर्मिणाम्। यथा अग्नेर्ज्वलनं तृणादिसंयोगजत्वात् तद्वत् न तु नित्यस्यामूर्तस्या संयोगविभागधर्मिणः संयोगजदृष्ट्याद्यनित्यधर्मवत्वं संभवति। तथा च श्रुतिः न हि द्रष्टुर्दृष्टेर्विपरिलोपो विद्यते इत्याद्या। एवं तर्हि द्वे दृष्टि चक्षुषो नित्या दृष्टिः नित्या चात्मनः। तथा च द्वे श्रुति श्रोत्रस्यानित्या नित्या चात्मस्वरूपस्य। तथा द्वे मति विज्ञाति बाह्या बाह्ये। एवं ह्येव चेयं श्रुतिरुपपन्ना भवति दृष्टिर्द्रष्टा श्रुतेः श्रोता इत्याद्या। लोकेऽपि प्रसिद्धं चक्षुषस्तिमिरागमापाययोः नष्टा दृष्टिः जाता दृष्टिः इति चक्षुर्दृष्टेरनित्यत्वम्। तथा च श्रुतिमत्यादीनामात्मदृष्ट्यादीनां च नित्यत्वं प्रसिद्धमेव लोके। वदति ह्युद्धृतचक्षुः स्वप्नेऽद्य मया भ्राता दृष्टा इति। तथा अवगतबाधिर्यः स्वप्ने श्रुतो मन्त्रोऽद्येत्यादि। यदि चक्षुः संयोगजैवात्मनो नित्या दृष्टिस्तन्नाशे नश्येत् तदा उद्धृतचक्षुः स्वप्ने नीलपीतादिना पश्येत्। न हि द्रष्टुर्दृष्टेः इत्याद्या च श्रुतिः अनुपपन्ना स्यात्। तच्चक्षुः पुरुषे येन स्वप्नं पश्यति इत्याद्या च श्रुतिः नित्या आत्मनो दृष्टिर्बाह्यानित्यदृष्टेर्ग्राहिका। बाह्यदृष्टेश्च उपजनापायाद्यनित्यधर्मवत्वात् ग्राहिकाया आत्मदृष्टेस्तद्वदवभासत्वमनित्यत्वादि भ्रान्तिनिमित्तं लोकस्येति युक्तम्। यथा भ्रमणादिधर्मवदलातादिवस्तुविषयदृष्टिरपि भ्रमतीव तद्वत्। तथा च श्रुतिः ध्यायतीव लेलायतीव इति। तस्मादात्मदृष्टेर्नित्यत्वान्न यौगपद्यमयौगपद्यं वा अस्ति। बाह्यानित्यदृष्ट्युपाधिवशात् तु लोकस्य तार्किकाणां च आगमसम्प्रदायवर्जितत्वात् अनित्य आत्मनो दृष्टिरिति भ्रान्तिरुपपन्नैव। जीवेश्वरपरमात्मभेदकल्पना च एतन्निमित्तैव। तथा अस्ति नास्ति
इत्याद्याश्च यावन्तो वाङ्मनसयोर्भेदा यत्रैकं भवन्ति तद्विषयाया नित्याया दृष्टिर्निर्विशेषायाः अस्ति नास्ति एकं न गुणवदगुणं जानाति न जानाति क्रियावदक्रियं फलवदफलं सबीजं निर्बीजं सुखं दुःखं मध्यममध्यं शून्यमशून्यं परोहमन्यः इति वा सर्ववाक्प्रत्ययागोचरे स्वरूपे यो विकल्पयितुमिच्छति स नूनं खमपि चर्मवद्वेष्टयितुमिच्छति सोपानमिव च पद्भ्यामारोढुं जलेखे च मीनानां वयसां च पदं दिदृक्षते नेति नेति यतो वाचो निवर्तन्ते इत्यादिश्रुतिभ्यः को अद्धा वेद इत्यादिमन्त्रवर्णात् कथं तर्हि तस्य स म आत्मेति वेदनम् ब्रूहि केन प्रकारेण तमहं स म आत्मेति विद्याम् अत्राख्यायिकामा चक्षते कश्चित् किल मनुष्यो मुग्धः कैश्चिदुक्तः कस्मिंश्चिदपराधे सति धिक्त्वां नासि मनुष्य इति स मुग्धतया आत्मनो मनुष्यत्वं प्रत्याययितुं कञ्चिदुपेत्याह ब्रवीतु भवान् कोऽहमस्मीति स तस्य मुग्धतां ज्ञात्वा आह क्रमेण बोधयिष्यामीति स्थावराद्यात्मभावमपोह्य न त्वममनुष्य इत्युक्तोपरराम स तं मुग्धः प्रत्याह भवान् मां बोधयितुं प्रवृत्तस्तूष्णीं बभूव किं न बोधयतीति तादृगेव तद्भवतो वचनम् नास्य मनुष्य इत्युक्तेऽपि मनुष्यत्वमात्मनो न प्रतिपद्यते यः स कथं मनुष्योऽसीत्युक्तोऽपि मनुष्यत्वमात्मनः प्रतिपद्येत तस्माद्यथाशास्त्रोपदेश एवात्मावबोधविधिः नान्यः न ह्यग्निर्दाह्यं तृणादि अन्येन केनचिद्दग्धुं शक्यम् अत एव शास्त्रमात्मस्वरूपं बोधयितुं प्रवृत्तं स तमनुष्यत्वप्रतिषेधेनेव नेति नेति इत्युक्तोपरराम तथा अनन्तरमबाह्याम् अयमात्मा ब्रह्म सर्वानुभूः इत्यनुशासनम् तत्त्वमसि यत्र त्वस्य सर्वमात्मैवाभूत् तत्केन कं पश्येत् इत्येवमाद्यपि च यावदयमेव यथोक्तमिममात्मानं न वेत्ति तावदयं ब्राह्मानित्यदृष्टिलक्षणमुपाधिमात्मत्वेनोपेत्य अविद्यया उपाधिधर्मानात्मनो मन्यमानो ब्रह्मादिस्तम्भपर्यन्तेषु स्थानेषु पुनः पुनरावर्तमानः अविद्याकामकर्मवशात् संसरति स एवं संसरन् उपात्तदेहेन्द्रियसङ्घातं त्यजति त्यक्त्वा अन्यमुपादत्ते पुनः पुनरेवमेव नदी स्रोतोवज्जन्ममरणप्रबन्धाविच्छेदेन वर्तमानः काभिरवस्थाभिर्वर्तते इत्येतमर्थम् दर्शयन्त्याः श्रुतिः वैराग्यहेतोः पुरुषे हा वा अयमादितो गर्भो भवति यदेतद्रेतस्तदेतत्सर्वेभ्योऽङ्गेभ्यस्तेजः सम्भूतमात्मन्येवात्मानं बिभर्ति तद्यथा स्त्रियां सिञ्चत्यथैनज्जनयति तदस्य प्रथमं जन्म
अयमेवाविद्या कामकर्माभिमानवान् यज्ञादिकर्मा कृत्वा अस्माल्लोकाद्धूमादिक्रमेण चन्द्रमसं प्राप्य क्षीणकर्मा वृष्ट्यादिक्रमेण इमं लोकं प्राप्य अन्नभूतः पुरुषाग्नौ हुतः। तस्मिन् पुरुषे ह वै अयं संसारी रसादिक्रमेण आदितः प्रथमतः रेतोरूपेण गर्भो भवतीति एतदाह। यदेतत्पुरुषे रेतः तेन रूपेणेति तच्च एतत् रेतः अन्नमयस्य पिण्डस्य सर्वेभ्यः अङ्गेभ्यः अवयवेभ्यो रसादिलक्षणेभ्यः तेजः साररूपं शरीरस्य सम्भूतं परिनिष्पन्नं तत् पुरुषस्य आत्मभूतत्वादात्मा तमात्मानं रेतोरूपेण गर्भीभूतम् आत्मन्येव स्वशरीर एव आत्मानं बिभर्ति धारयति। तत् रेतः स्त्रियां सिञ्चति यदा यस्मिन् काले भार्या ऋतुमती तस्यां योषाग्नौ स्त्रियां सिञ्चति उपगच्छन् अथ तदा येन एतद्रेतः आत्मनो गर्भरूपं जनयति पिता। ततस्य पुरुषस्य स्थानान्निर्गमनं रेतः सेककाले रेतोरूपेण अस्य संसारिणः प्रथमं जन्म प्रथमावस्थाभिव्यक्तिः। तदेतदुक्तं पुरस्तात् असावात्मा अमुमात्मानम् इत्यादिना। तत्स्त्रिया आत्मभूयं गच्छति यथा स्वं गं तथा तस्मादेनाम्ना हीनस्ति सास्यैतमात्मानमत्र गतं भावयति। तत् रेतः यस्यां स्त्रियां सिक्तं सत्तस्याः स्त्रियाः आत्मभूयम् आत्माव्यतिरेकतां यथा पितुः एवं गच्छति प्राप्नोति यथा स्वं गं स्तनादि तथा तद्वदेव। तस्माद्धेतोः येनां मातरं स गर्भो न हीनस्ति पिटकादिवत् यस्मात् स्तनादि स्वाङ्गवदात्मभूयं गतं तस्मान्न हीनस्ति न बाधत इत्यर्थः। स अन्तर्वत्नि एतमस्य भर्तुरात्मानम् अत्र आत्मन उदरे गतं प्रविष्टं बुद्ध्वा भावयति वर्धयति परिपालयति गर्भविरुद्धाशनादिपरिहारम् अनुकूलाशनाद्युपयोगं च कुर्वति। स भावयित्री भावयितव्या भवति तं स्त्रीगर्भं बिभर्ति सोग्र एव कुमारं जन्मनोग्रेधि भावयति। स यत्कुमारं जन्मनोग्रेधि भावयत्यात्मानमेव तद्भावयत्येषां लोकानां सन्तत्या एवं सन्तता हि मे लोकास्तदस्य द्वितीयं जन्म। स भावयित्री वर्धयित्री भर्तुरात्मनो गर्भभूतस्य भावयितव्या वर्धयितव्या च भर्त्रा भवति। न ह्युपकारप्रत्युपकारमन्तरेण लोके कस्यचित् केनचित् सम्बन्ध उपपद्यते। तं गर्भं स्त्री यथोक्तेन गर्भधारणविधानेन बिभर्ति धारयति अग्रे प्राग्जन्मनः। सः पिता अग्रे एव पूर्वमेव जातमात्रं कुमारं जन्मनः अधि ऊर्ध्वं जन्मनः जातं कुमारं जातकर्मादिना पिता भावयति। सः पिता यस्मात् कुमारं जन्मनः अधि ऊर्ध्वम् अग्रे जातमात्रमेव जातकर्मादिना यद्भावयति तत् आत्मानमेव भावयति। पितुरात्मैव हि पुत्ररूपेण जायते।
तथा ह्युक्तं पतिर्जायां प्रविशति इत्यादि। तत्किमर्थमात्मानं पुत्ररूपेण जनयित्वा भावयतीति उच्यते। येषां लोकानां सन्तत्यै अविच्छेदायेत्यर्थः। विच्छिद्यैरन्हि मे लोकाः पुत्रोत्पादनादि यदि न कुर्युः। एवं पुत्रोत्पादनादिकर्माविच्छेदेनैव सन्तताः प्रबन्धरूपेण वर्तन्ते हि यस्मात्तिमे लोकाः। तस्मात् तदविच्छेदाय तत्कर्तव्यं न मोक्षायेत्यर्थः। ततस्य संसारिणः कुमाररूपेण मातुरुदराद्यनिर्गमनम्। तत्रेतोरूपापेक्षया द्वितीयं जन्म द्वितीयावस्थाभिव्यक्तिः। सोऽस्यायमात्मा पुण्येभ्यः कर्मभ्यः प्रतिधीयते। अथास्यायमितर आत्मा कृतकृत्यो वयोगतः प्रैति स इतः प्रयन्नेव पुनर्जायते तदस्य तृतीयं जन्म। अस्य पितुः सोऽयं पुत्रात्मा पुण्येभ्यः शास्त्रोक्तेभ्यः कर्मभ्यः कर्मनिष्पादनार्थं प्रतिधीयते। पितुः स्थाने पित्रा यत्कर्तव्यं तत्करणाय प्रतिनिधीयत इत्यर्थः। तथा च सम्प्रत्तिविद्यायां वाजसनेयके पित्रानुशिष्टोऽहं ब्रह्माहं यज्ञ इत्यादि प्रतिपद्यते इति। अथ अनन्तरं पुत्रे निवेश्यात्मनो भारम् अस्य पुत्रस्य इतरः अयं यः पित्रात्मा कृतकृत्यः। कर्तव्यात् ऋणत्रयात् विमुक्तः कृतकर्तव्य इत्यर्थः। वयोगतः गतवयाः जीर्णः सन् प्रैतिम्रियते। सः इतः अस्मात् प्रयन्नेव शरीरं परित्यजन्नेव तृणजलोकादिवत् देहान्तरमुपाददानः कर्मचितं पुनर्जायते। तदस्य मृत्वा प्रतिपत्तव्यं यत् तत् तृतीयं जन्म। ननु संसरतः पितुः सकाशाद्रेतोरूपेण प्रथमं जन्म। तस्यैव कुमाररूपेण मातुर्द्वितीयं जन्मोक्तम्। तस्यैव तृतीये जन्मनि वक्तव्ये प्रयतस्तस्य पितुर्यज्जन्म। तत्तृतीयमिति कथमुच्यते? नैष दोषः पिता पुत्रयोरेकात्मत्वस्य विवक्षितत्वात्। सोऽपि पुत्रः स्वपुत्रे भारं निधाय इतः प्रयन्नेव पुनर्जायते यथा पिता। तदन्यत्रोक्तमितरत्राप्युक्तमेव भवतीति मन्यते श्रुतिः। पिता पुत्रयोरेकात्मत्वात् तदुक्तं ऋषिणा। गर्भे नु सन्नन्वेषामवेदमहं देवानां जनिमानि विश्वा। शतं मा पुर आयसिररक्षन्नधः श्येनो जवसा निरदीयमिति गर्भ एवैतच्छयानो वामदेव एवमुवाच। एवं संसरन्नवस्थाभिव्यक्तित्रयेण जन्ममरणप्रबन्धारूढः सर्वो लोकः संसारसमुद्रे निपतितः कथञ्चिद्यदा श्रुत्युक्तमात्मानं विजानाति यस्यां कस्याञ्चिदवस्थायाम् तदैव मुक्तसर्वसंसारबन्धनः कृतकृत्यो भवतीत्येतद्वस्तु तत्-ऋषिणा मन्त्रेणापि उक्तमित्याह। गर्भे नु मातुर्गर्भाशय एव सन् नु इति वितर्के।
अनेकजन्मान्तरभावना परिपाकवशात् येषां देवानां वागज्ञादीनां जनिमानि जन्मानि विश्वानि सर्वाणि अन्ववेदम् अहं अहो अनुभूतवानस्मीत्यर्थः। शतम् अनेकाः बह्व्यः मां पुरः आयसीः आयस्यो लोहमय्य इवाभेद्यानि शरीराणीत्यभिप्रायः। आरक्षन् रक्षितवत्यः संसारपाशनिर्गमनात् अधः। अथ श्येन इव जालं भित्त्वा जवसा आत्मज्ञानकृतसामर्थ्येन निरदीयं निर्गतोऽस्मि। अहो गर्भ एव शय्यानो वामदेवः ऋषिः एवमुवाच एतत् स एवं विद्वानस्माच्छरीरभेदादूर्ध्व उत्क्रम्यामुष्मिन् स्वर्गे लोके सर्वान् कामानाप्त्वामृतः समभवत् इति चतुर्थः खण्डः। सः वामदेव ऋषिः यथोक्तमात्मानम् एवं विद्वान् अस्मात् शरीरभेदात् शरीरस्य अविद्यापरिकल्पितस्य आयसवदनिर्भेद्यस्य जननमरणाद्यनेकानर्थशताविष्टशरीरप्रबन्धस्य परमात्मज्ञानामृतोपयोगजनितवीर्यकृतभेदात् शरीरोत्पत्तिबीजाविद्यादिनिमित्तोपमर्दहेतोः शरीरविनाशादित्यर्थः। ऊर्ध्वः परमात्मभूतः सन् अधोभवात् संसारात् उत्क्रम्य ज्ञानावद्योतितामलसर्वात्मभावमापन्नः सन् अमुष्मिन् यथोक्ते अजरे मरे मृते भये सर्वज्ञे पूर्वेण परेऽनन्तरे बाह्ये प्रज्ञानामृतैकरसे स्वर्गे लोके स्वस्मिन्नात्मनि स्वे स्वरूपे अमृतः समभवत् आत्मज्ञानेन पूर्वमाप्तकामतया जीवन्नेव सर्वान् कामानाप्त्वा इत्यर्थः। द्विर्वचनं सफलस्य सोदाहरणस्य आत्मज्ञानस्य परिसमाप्तिप्रदर्शनार्थम् इति चतुर्थखण्डभाष्यम्। इति श्रीमत्परमहंसपरिव्राजकाचार्यस्य श्रीगोविन्दभगवत्पूज्यपादशिष्यस्य श्रीमच्छङ्करभगवतः कृतौ ऐतरेयोपनिषद्भाष्ये द्वितीयोऽध्यायः। तृतीयः अध्यायः पञ्चमः खण्डः ब्रह्मविद्यासाधनकृतसर्वात्मभावफलावाप्तिं वामदेवाद्याचार्यपरम्परया पारम्पर्यश्रुत्यावद्योत्यमानां ब्रह्मवित्परिषद्यत्यन्तप्रसिद्धाम् उपलभमाना मुमुक्षवो ब्राह्मणा अधुनातनाः ब्रह्म जिज्ञासवः अनित्यात् साध्यसाधनलक्षणात् संसारात् जीवभावाद्व्याविवृत्सवो विचारयन्तः अन्योन्यं पृच्छन्ति कथं कोऽयमात्मेति वयमुपास्महे कतरः स आत्मा येन वा पश्यति येन वा शृणोति येन वा गन्धानाजिघ्रति येन वा वाचं व्याकरोति येन वा स्वादु चास्वादु च विजानाति। यमात्मानम् अयमात्मा इति साक्षात् वयमुपास्महे कः स आत्मेति। यं चात्मानमयमात्मेति साक्षादुपासिनो वामदेवः अमृतः समभवत् तमेव वयमप्युपास्महे को नु खलु स आत्मेति एवं जिज्ञासापूर्वमन्योन्यं पृच्छताम् अतिक्रान्तविशेषविषयश्रुतिसंस्कारजनिता स्मृतिरजायत तं प्रपदाभ्यां प्रापद्यत ब्रह्मेमं पुरुषं स एतमेव सीमानं विदार्य एतया द्वारा प्रापद्यत एतमेव पुरुषं द्वे ब्रह्मणि इतरेतरप्रातिकूल्येन प्रतिपन्ने इति।
ते चास्य पिण्डस्यात्मभूते तयोरन्यतर आत्मोपास्यो भवितुमर्हति। योत्रोपास्यः कतरः स आत्मा इति विशेषनिर्धारणार्थं पुनरन्योन्यं पप्रच्छुर्विचारयन्तः। पुनस्तेषां विचारयतां विशेषविचारणास्पदविषया मतिरभूत्। कथं द्वे वस्तूनि अस्मिन् पिण्डे उपलभ्येते, अनेकभेदभिन्नेन करणेन येनोपलभते, यश्चैक उपलभते करणान्तरोपलब्धिविषयस्मृतिप्रतिसन्धानात्। तत्र न तावत् येनोपलभते स आत्मा भवितुमर्हति, केन पुनरुपलभत इति उच्यते। येन वा चक्षुर्भूतेन रूपं पश्यति, येन वा शृणोति श्रोत्रभूतेन शब्दं, येन वा घ्राणभूतेन गन्धानाजिघ्रति, येन वा वाक्करणभूतेन वाचं नामात्मिकां व्याकरोति गौरश्व इत्येवमाद्याम् साध्वसाध्विति च, येन वा जिह्वाभूतेन स्वादु च अस्वादु च विजानातीति। यदेतद्धृदयं मनश्चैतत् संज्ञानमाज्ञानं विज्ञानं प्रज्ञानं मेधा दृष्टिर्धृतिर्मतिर्मनीषा ज्योतिः स्मृतिः संकल्पः क्रतुरसुः कामो वश इति। सर्वाण्येवैतानि प्रज्ञानस्य नामधेयानि भवन्ति। किं पुनस्तदेकमनेकधा भिन्नं करणमिति उच्यते। यदुक्तं पुरस्तात् प्रजानां रेतो हृदयं हृदयस्य रेतो मनः मनसा सृष्ट आपश्च वरुणश्च हृदयान्मनो मनसश्चन्द्रमाः तदेवैतद्धृदयं मनश्च एकमेव तदनेकधा। एतेनान्तःकरणेनैकेन चक्षुर्भूतेन रूपं पश्यति, श्रोत्रभूतेन शृणोति, घ्राणभूतेन जिघ्रति, वाग्भूतेन वदति, जिह्वाभूतेन रसयति, स्वेनैव विकल्पनारूपेण मनसा संकल्पयति, हृदयरूपेणाध्यवस्यति। तस्मात् सर्वकरणविषयव्यापारकमेकमिदं करणं सर्वोपलब्ध्यर्थमुपलब्धुः। तथा च कौशीतकिनां प्रज्ञया वाचं समारुह्य वाचा सर्वाणि नामान्याप्नोति, प्रज्ञया चक्षुः समारुह्य चक्षुषा सर्वाणि रूपाण्याप्नोति इत्यादि। वाजसनेयके च मनसा ह्येव पश्यति, मनसा शृणोति, हृदयेन हि रूपाणि विजानाति इत्यादि। तस्माद्धृदयमनोवाच्यस्य सर्वोपलब्धिकरणत्वं प्रसिद्धम्। तदात्मकश्च प्राणः, यो वै प्राणः, स प्रज्ञा, या वै प्रज्ञा स प्राणः इति हि ब्राह्मणम्। करणसंहतिरूपश्च प्राण इत्यवोचाम प्राणसंवादादौ। तस्माद्यत्पद्भ्यां प्रापद्यत तद्ब्रह्म तदुपलब्धुरुपलब्धिकरणत्वेन गुणभूतत्वान्नैव तद्वस्तु ब्रह्म उपास्य आत्मा भवितुमर्हति। पारिशेष्याद्यस्योपलब्धुरुपलब्ध्यर्थ एतस्य हृदयमनोरूपस्य करणस्य वृत्तयो वक्ष्यमाणाः। स उपलब्ध उपास्य आत्मा नोऽस्माकं भवितुमर्हतीति निश्चयं कृतवन्तः।
तदन्तःकरणोपाधिस्थस्योपलब्धुः प्रज्ञानरूपस्य ब्रह्मण उपलब्ध्यर्था या अन्तःकरणवृत्तयो बाह्यान्तर्वर्तिविषयविषयाः ता इमा उच्यन्ते। संज्ञानं संज्ञप्तिः चेतनभावः, आज्ञानम् आज्ञप्तिः ईश्वरभावः, विज्ञानं कलादिपरिज्ञानं, प्रज्ञानं प्रज्ञप्तिः प्रज्ञता, मेधा ग्रन्थधारणसामर्थ्यं, दृष्टिः इन्द्रियद्वारा सर्वविषयोपलब्धिः, धृतिः धारणम् अवसन्नानां शरीरेन्द्रियाणां ययोत्तम्भनं भवति। धृत्या शरीरमुद्वहन्ति इति हि वदन्ति। मतिः मननम्, मनीषा तत्र स्वातन्त्र्यं, ज्योतिः चेतसो रुजादिदुःखित्वभावः, स्मृतिः स्मरणम्, संकल्पः शुक्लकृष्णादिभावेन संकल्पनं रूपादीनां, क्रतुः अध्यवसायः, असुः प्राणनादिजीवनक्रियानिमित्ता वृत्तिः, कामः असंनिहितविषयाकाङ्क्षा तृष्णा, वशः स्त्रीव्यतिकराद्यभिलाषः इत्येवमाद्या अन्तःकरणवृत्तयः उपलब्धुरुपलब्ध्यर्थत्वात् शुद्धप्रज्ञानरूपस्य ब्रह्मण उपाधिभूतास्तदुपाधिजनितगुणनामधेयानि संज्ञानादीनि सर्वाण्येवैतानि प्रज्ञप्तिमात्रस्य प्रज्ञानस्य नामधेयानि भवन्ति, न स्वतः साक्षात्। तथा चोक्तं प्राणन्नेव प्राणो नाम भवति इत्यादि। एष ब्रह्मैष इन्द्र एष प्रजापतिरेते सर्वे देवा इमानि च पञ्च महाभूतानि पृथिवी वायुराकाश आपो ज्योतिषीत्येतानीमानि च क्षुद्रमिश्राणि वा बीजानीतराणि चेतराणि चाण्डजानि च जारुजानि च स्वेदजानि चोद्भिज्जानि चाश्वा गावः पुरुषा हस्तिनो यत्किञ्चेदं प्राणि जङ्गमं च पतत्री च यच्च स्थावरम् सर्वं तत्प्रज्ञानेत्रं प्रज्ञाने प्रतिष्ठितं प्रज्ञानेत्रो लोकः प्रज्ञा प्रतिष्ठा प्रज्ञानं ब्रह्म स एषः प्रज्ञानरूप आत्मा ब्रह्म अपरं सर्वशरीरस्थः प्राणः प्रज्ञात्मा अन्तःकरणोपाधिष्वनुप्रविष्टो जलभेदगतसूर्यप्रतिबिम्बवत् हिरण्यगर्भः प्राणः प्रज्ञात्मा एष एव इन्द्रः गुणात् देवराजो वा एष प्रजापतिः यः प्रथमजः शरीरी यतो मुखादिनिर्भेदद्वारेणाज्ञादयो लोकपाला जाताः स प्रजापतिरेष एव। येऽपि एते अज्ञादयः सर्वे देवा एष एव। इमानि च सर्वशरीरोपादानभूतानि पञ्च पृथिव्यादीनि महाभूतानि अन्नान्नादत्वलक्षणानि एतानि। किञ्च इमानि च क्षुद्रमिश्राणि क्षुद्रैरल्पकैर्मिश्राणि इव शब्दः अनर्थकः सर्पादीनि। बीजानि कारणानि इतराणि चेतराणि च द्वैराश्येन निर्दिश्यमानानि। कानि तानि उच्यन्ते। अण्डजानि पक्ष्यादीनि, जारुजानि जरायुजानि मनुष्यादीनि, स्वेदजानि योकादीनि, उद्भिज्जानि च वृक्षादीनि। अश्वाः गावः पुरुषाः हस्तिनः अन्यच्च यत्किञ्चेदं प्राणी। किं तत् जङ्गमं यच्चलति पद्भ्यां गच्छति।
यच्च पतति आकाशेन पतनशीलं यच्च स्थावरम् अचलम् सर्वं तत् अशेषतः प्रज्ञानेत्रम् प्रज्ञप्तिः प्रज्ञा तच्च ब्रह्मैव नीयतेनेति नेत्रम् प्रज्ञानेत्रं यस्य तदिदं प्रज्ञानेत्रम् प्रज्ञाने ब्रह्मण्युत्पत्तिस्थितिलयकालेषु प्रतिष्ठितम् प्रज्ञाश्रयमित्यर्थः। प्रज्ञानेत्रो लोकः पूर्ववत् प्रज्ञाचक्षुर्वा सर्व एव लोकः प्रज्ञा प्रतिष्ठा सर्वस्य जगतः तस्मात् प्रज्ञानं ब्रह्म तदेतत्प्रत्यस्तमितसर्वोपाधिविशेषं सत् निर्जनं निर्मलं निष्क्रियं शान्तम् एकम् अद्वयं नेति नेति इति सर्वविशेषापोहसंवेद्यं सर्वशब्दप्रत्ययागोचरं तदत्यन्तविशुद्धप्रज्ञोपाधिसम्बन्धेन सर्वज्ञमीश्वरं सर्वसाधारणाव्याकृतजगद्बीजप्रवर्तकं नियन्तृत्वादन्तर्यामि भवति। तदेव व्याकृतजगद्बीजभूतबुद्ध्यात्माभिमानलक्षणं हिरण्यगर्भभवति। तदेव अन्तरण्डोद्भूतप्रथमशरीरोपाधिमत् विराट् प्रजापतिभवति। तदुद्भूताज्ञाद्युपाधिमत् देवता भवति। तथा विशेषशरीरोपाधिष्वपि ब्रह्मादिस्तम्भपर्यन्तेषु तत्तन्नामरूपलाभो ब्रह्मणः तदेवैकं सर्वोपाधिभेदभिन्नं सर्वैः प्राणिभिस्तार्किकैश्च सर्वप्रकारेण ज्ञायते विकल्प्यते च अनेकधा। एतमेके वदन्त्यग्निं मनुमन्ये प्रजापतिम् इन्द्रमेके परे प्राणमपरे ब्रह्म शाश्वतम् इत्याद्या स्मृतिः। स एतेन प्रज्ञेनात्मनास्माल्लोकादुत्क्रम्यामुष्मिन् स्वर्गे लोके सर्वान् कामानाप्त्वामृतः समभवत् इति पञ्चमः खण्डः। स वामदेवोऽन्यो वा एवं यथोक्तं ब्रह्म वेद प्रज्ञेनात्मना येनैव प्रज्ञेन आत्मना पूर्वे विद्वांसोऽमृता अभूवन् तथा अयमपि विद्वान् एतेनैव प्रज्ञेन आत्मना अस्मात् लोकात् उत्क्रम्येत्यादि व्याख्यातम्। अस्माल्लोकादुत्क्रम्य अमुष्मिन् स्वर्गे लोके सर्वान् कामान् आप्त्वा अमृतः समभवदित्योमिति। इति पञ्चमखण्डभाष्यम्।